श्रीवेङ्कटेश श्रीनिवासो लक्ष्मीपतिर्नामयः अमृतांशो जगद्बन्धो गोविन्दः शाश्वतः प्रभुः शेषाद्रिनिलयो देवः केशवो मधुसूदनः अमृतो माधवः कृष्णः श्रीहरिः ज्ञानपञ्जरः श्रीवत्सवक्ष सर्वेशो गोपालः पुरुषोत्तमः गोपीश्वरः परं ज्योति वैकुण्ठपतिरव्ययः सुधा तनुर्यादवेन्द्रो नित्ययौनरूपवान् चतुर्वेदात्मको विष्णुरचितः पद्मिनीप्रियः धरापति सुरसतिर्निर्नलो देवपूजितः चतुर्भुजचक्रधरा श्रीधामा त्रिगुणाश्रयः निर्विकल्पो निष्कलङ्को निरातङ्को निरञ्जनः निराभासो नित्यतृप्तो निर्गुणो निरुपद्रवः गदाधरसारपाणिर्नङ्खी शङ्खधारणः अनेकमूर्तिरव्यक्तः कटिहस्तो परप्रदः अनेकात्मधीनबन्धुरार्तलोको भयप्रदः आकाशराजवरदो योगिहृत्पद्मन्दिरः दामोदरो जगत्पालः पापघ्नो भक्तवत्सलः त्रिविक्रमसिंसुमारो जटामकुटशोभितः शङ्खमध्यल्लसन्मञ्जुकिङ्किणाढ्यकरण्डकः नीलमेघश्यामतनुर्बिल्वपत्रार्चनप्रियः जगद्वापी जगत्कर्ता जगत्साक्षी जगत्पतिः चिन्तितार्थप्रदो जिष्णुः दासार्हो दशरूपभृत् देवकीनन्दनः सौरी हयग्रीवो जनार्दनः कन्या श्रवणतारेज्य पीताम्बरधरो नगः वनमाली पद्मनाभो मृगयासक्तमानसः अश्वारूढः खड्गधारी धनार्जनसमुत्सुकः घनसारलसन्मन्ध्य कस्तूरी तिलकोज्ज्वलः सच्चिदानन्दरूप च जगन्मङ्गलदायकः यज्ञरूपयज्ञभोक्तचिन्मयः परमेश्वरः परमार्थप्रदस्थान्तः श्रीमान् दोर्दण्डविक्रमः परात्परः परब्रह्म श्रीविभुजनगतीश्वरः एवं श्रीवेङ्कटेशनाम्नामष्टोत्तरशतं पठतां शृणुतां भक्त्वा सर्वाभीष्टप्रदं शुभं त्रिसन्ध्यं यः पठेन्नित्यं सर्वान् कामनावाप्नुयात्। श्रीवेङ्कटेश्वर अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।